व्याख्या मुद्रां कर सरसजे पुस्तकं शंखचक्रे बिभ्रत भिन्न स्फटिकुचिरे पुंडरीके ऋषण्णः अम्लान श्रीरमृत विशदैरंशभ प्लावयन्मां आविर्भूयाद्दनघमहिमा मानसे वागदीश कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुख पटले संबद्धा समीपे विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् व्यामुखपटलस्य संस्थापकः प्रबन्धकश्च डाक्टर् राजकुमारः समेषां स्वागतं वर्धते तस्मिन् महाभाष्यव्याख्याने। अधुना महाभाष्यस्य प्रथमाध्यायस्य तृतीयपादस्य सूत्राणां भाष्यं चलति। ह्यस्तने चुटु इति सूत्रस्य भाष्यविचारः सम्पन्नः अभवत्, अथ च तस्लोक इति सूत्रस्य भाष्यं प्रारभत। अद्यापि तस्यैव सूत्रस्य अवशिष्टस्य भाष्यस्य चर्चा क्रियते। अत्र एका जिज्ञासा भवति अनुबंध विषय, अनुबंधा नाम अनुबंधो नाम इति संगकत्वम् अनुबंधत्वम् इति प्राय समेपि दार्शनिकाः श्रुति वदन्ति। तत्र प्रश्नः भवति अथ यस्य अनुबंधः आसज्यते किं स तस्य एकांतो भवति आहुश्वित् अनेकांतः। अत्र भाष्यकारेण यह प्रश्नः विहितः, यस्य अनुबंधः असज्यते संबध्यते किं स तस्य एकांतः भवति आहुषित अनेकांतः। अत्र एकांत इति शब्दस्य अवयो विषये तत्र शब्दः प्रयुक्तो वर्तते। एतस्य तात्पर्यं कैयटः एकादेशः इति कृतवान्, एकान्तः नाम एकदेशः। पुनः तस्य अर्थं कृतवान् एकदेशपदस्य अवयवः इत्यर्थः। अत्र एकान्तशब्देन अवयवः इति अर्थः कथं सम्पद्यते इति प्रश्नः भवितुमर्हति। यतो हि एकांत एकश्चासौ अन्तः इति एकांतः, अथवा एकः अन्तः यस्य इति एकांतः, कः समासः अत्र भवति? एकः अन्तः यस्य इति चेत् स्वीक्रियते कि सर्वसमुदायस्य अन्तः एकः एव भवति, भिन्नः न भवितुमर्हति। अवयवस्य तथा सत्त्वात् अन्तद्वयं न भवति कस्यापि समुदायस्य, तर्हि अन्तपदस्य अर्थः कः? एक इति पदस्य अर्थः कः? एकान्त इति शब्दे समुदायस्य अर्थः अत्र एकदेशः, तस्यापि अर्थः अवयवः इति कृतः वर्तते तत्र कैयटेन। कथम् अयम् अर्थः एकस्य विहितः? अत्र विचारणीयमस्ति। अत्र अन्तशब्दः अन्त्यावयवपदार्थकः, अन्ता नाम अन्त्यावयवः। एकः एकशब्दः यथा एकसङ्ख्यावाचि भवति तथैव प्रधानप्रधानवाचि भवति। एकः नाम प्रधानः, एकः प्रधानः अन्ते अन्त्यावयवे यः सः एकान्तः, अर्थात् अन्त्यावयवे यः प्रधानः भवति। एकः अन्तः अन्त्यावय अन्ते अन्त्यावयवे प्रधान अन्त्यावयवे यस्मिन् यस्मिन् सः एकान्तः। एकः प्रधानः अन्त्यावयवे
यः सः दन्त्यवयवे इति उक्ते अत्र एकः प्रधानः अन्तः अन्त्यवयवे इति एकान्तः इत्येव तत्र समासः अत्र बहुव्रीहिसमासः भवितुमर्हति तथा रीत्या तर्हि अन्त्यवयवे प्रधानः कः भवति अन्तशब्दः तत्र अन्त प्रधानः भवति अवयव प्रधानः भवति तत्र मुख्यतया अवयवस्य प्राधान्यम् रतः अत्र एकान्तपदेन अवयवस्य ग्रहणं भवति एकः प्रधानः अन्ते अन्त्यावयवे यः सः एकान्तः तत्र समासः भवति सुप्सुपा इति सूत्रेण परतः अत्र एकान्तशब्दः अवयववाचि भवति अनया रीत्या एवम् अत्र एकान्तपदिने अवयवपदार्थः गम्यते एकान्तः नाम अवयवः यस्य अनुबन्धः असज्जते यस्य तत्र प्रत्ययवाचकपदस्य आगमवाचकपदस्य आदेशवाचकपदस्य यत्र अनुबन्धः असज्जते तत्र सम्बद्धो भवति सम्बध्यते वा तस्य समुदायस्य प्रत्ययागमादेश रूपस्य सः अनुबन्धः अवयवः भवति अनवयवो वा भवति इति प्रश्नः तत्र कथमत्र सन्देहः भवति अयम् अवयवो वा भवति अनवयवो वा भवति एतस्मिन् विषये कैयटः सम्यक् जातः सः कथयति अनेकान्तस्तूपलक्षणमेव केवलम् अनेकान्तपक्षे तत्र उपलक्षणं भवति अनुबन्धः यदा पूर्वदिने अस्माभिः कथितम् उपलक्षणं द्विविधं लक्षणरूपं विशेषणरूपं वा विशेषणरूपं च विशेषणरूपेण तत्र भवति अविद्यमानत्वे सति द्रव्यावृतकत्वम् उपलक्षणत्वम् एतत् यल्लक्षणं वर्तते तत् लक्षणरूपं भवति विशेषणरूपं भवति यच्च स्वबोधकत्वे स्वेतरबोधकत्वं तत्र लक्षणरूपं भवति तत्र तस्मिन् तत्र तस्य अर्थस्य भिन्नस्य अर्थस्य प्राप्तिः भवति अर्थात् तस्य तत्सम्बद्धस्य अर्थस्य प्राप्तिः यदा गङ्गापदेन गङ्गापदार्थस्य भगीरथखातावच्छिन्नप्रवाहस्यापि ग्रहणं भवति लक्षणायां सत्यां तत्र तत्सम्बद्धतीरस्यापि ग्रहणं भवति तेन गङ्गायां घोषः इति वाक्यं चरितार्थं भवति फलतः अत्रापि स्वरूपद्वयं वर्तते अत्र च उपलक्षणपदं तत्र विशेषणरूपं विशेषणरूपबोधकं वर्तते अत एव अत्र अनेकान्तस्तूपलक्षणमेव केवलम् इति कैयटः व्याख्यातवान् अत्र उदाहरणमपि तेन दत्तं यथा गृहस्य काकः गृहस्य काकः इत्युक्ते काकवन्तो देवदत्तस्य गृहाः इति वाक्यं वर्तते कश्चन दूराद्देशात् समागतः देवदत्तस्य सम्बन्धी प्रथमवारं ग्रामे आगतवान् तदा स पृच्छति क्व देवदत्तस्य गृहं सः यं पृच्छति स वदति पश्यतु तावत् यस्मिन् गृहे काकः विद्यते स तदेव गृहं देवदत्तस्य गृहशब्दः पुल्लिङ्गो वर्तते नपुंसकलिङ्गोपि वर्तते पुल्लिङ्गे तत्र तावत् बहुवचने तस्य रूपं सामान्यतया भवति अत एव
काकवंतो देवदत्तस्य गृहाः इत्युक्तं वर्तते। यद्यपि यस्मिन् समये देवदत्त संबंधी जनः तस्य गृहस्य समीपं गच्छति तदा काको न भवति, किन्तु काक संबंधतया तद्गृहं पूर्वं तेन परिचितम्, फलतः तस्य तथा तस्य ज्ञानं भवति इति कृत्वा विशेषणरूपेण एतस्य उपलक्षणस्य प्रसक्तिः भवति। तत्रोपलम्भमानस्य रूपद्वयदर्शनात् वृक्षे शाखावलाकयोः, अत्र पश्यामः वृक्षे शाखावलाकयोः, अत्र शाखा तत्र एकान्तत्वेन प्रयुक्तो वर्तते, वलाका तत्र उपलक्षणत्वेन प्रयुक्तो वर्तते। उपलभ्यमानस्य रूपद्वयदर्शनात् अत्र रूपद्वयस्य दर्शनं भवति, यथा वृक्षे शाखावलाकयोः, अत्र वृक्षे शाखा भी दृश्यते बलाका भी दृश्यते, तरी बलाका इत्यत्र उपलक्षणत्व अमुकः वृक्षः तत्र वर्तते, यत्र शाखायां बलाका तिष्ठति एव रूपेण किञ्चित् वाक्यं स्यात्, तदा वृक्षे शाखा बलाकयोः इति विषये तत्र स एव वृक्षः वृक्षविशेषः वर्तते, यः खदिरः कथ्यते, आम्रो वा कथ्यते, धवः कथ्यते, एव रूपेण वृक्षविशेषस्य बोधः भवति। यस्मिन् यस्य शाखायां बलाका तिष्ठति स वृक्षः पलाशवृक्षः वर्तते, एव रूपेण कस्यचित् कथं वर्तते, अत्र शाखा शब्दो भी प्रयुक्तो वर्तते, बलाका शब्दो भी प्रयुक्तो वर्तते, अत्र वृक्षस्य उपलक्षकं बलाका भी भवति, शाखा भी तत्र युज्यते, शाखा भी तत्र दृश्यते, तर्हि अवयवत्वं कुत्र वर्तते, बलाकायां शाखायां वा इति प्रश्नः, तदा शाखायां तत्र अवयवत्वं तिष्ठति, बलाकायां तत्र अनवयत्वं तिष्ठति इति तस्य तात्पर्यम्। अत्रैव सन्देहः भवति कस्य क्व अवयत्वं क्व च अनवयत्वम्, अत एव तथापि अत्र स्थितिः वर्तते, अनुबन्धः शास्त्रे तत्र प्रत्यादिघटकतया प्रतीयते, तर्हि तस्य स्थितिरपि वर्तते, परंतु प्रयोग घटकतया न प्रतीयते, यथा अण प्रत्यक्ष क्रियते, अण इत्यत्र णकारः दृश्यते, किंतु अ इत्यत्र णकारः न दृश्यते, यथा उभगोरपत्यं पुमान औपगवः इत्युच्यते, अत्र तस्यापत्यम् इति सूत्रे अण इत्यस्य अनुवृत्तेः सत्वात् तस्यापत्यम् अण इति स्वरूपं भवति सूत्रस्य, तदा अत्र अणघटकतया अत्र णकारः दृश्यते, किन्तु यदा वृक्षशब्दात् तत्र उपगुशब्दात् अण् प्रत्ययः क्रियते तर्हि तत्र अ इत्येव तिष्ठति न तु तत्र णकारः, अतः तस्य अवयवत्वम् अस्ति न वा इति प्रश्नः अत्र भवति। भाष्यकारः एतस्य प्रश्नस्य उत्तरं ददाति, एकान्तः तत्रोपलब्धेः, अयम् अनुबन्धः स्वकीयबोधकस्य पदस्य अवयवः भवति, तस्मात् धेतोः अवयत्वं तत्र तत्रोपलब्धेः शास्त्र घटकतया उपलब्धि विषयत्वात्। तो शास्त्र घटक विधेय घटकतया, तो शास्त्रे यह विधेय वर्तते तद घटकतया उपलब्धि विषयत्वं तत्र वर्तते।
यथा प्राग दिव्यतो अण इति सूत्र अत्र अण अधिकार सूत्रम वर्तते अत्र अण इत्यत्र अण विधेयः भवति तत्र णकारः अनुबन्धः विधेय घटकतया उपलब्धि विषयता तत्र वर्तते कृत्वा तत्र अवयवत्वम् उपगु अ इत्यत्र सन दृश्यते अतः तत्र अनवयत्वं तिष्ठति अत्र एकान्तः इति यः अवयवः इत्यर्थः कुतः तत्रोपलब्धेः तत्रस्थः हि असौ उपलभ्यते तत्रस्थः सूत्रावयव सूत्र घटक विधेय घटकतया तत्र उपलब्धि विषयता तस्य वर्तते अतः तत्र अवयत्वं तिष्ठति तद्यथा वृक्षस्य शाखाः तो वृक्षस्य शाखा बहुवत्तौत वृक्षा वृक्षस्य शाखा इत्यत्र शाखा वृक्षस्य एकांततया उपलभ्यते अवयवतया उपलभ्यते अत्र कश्चन विचार कैटस्य वर्तते ननु यदेव संशय निमित्तं स एव कथं निश्चयेतु संशय निमित्तं तदेव यत्र अनुबन्धः तत्र अवयवो वा अनवयवो वा अत्र एकांत भवता कथ्यते स अवयवः तदं तत्र शास्त्र घटक विधेय घटकतया उपलब्धि उपलब्धि विषयत्वात् इति भवता उच्यते तत्र सैव कथं निश्चय हेतुस्य अत्र उच्यते सामर्थ्यात् अवधारणम् आश्रियते अर्थात् यत्र सामर्थ्यं तस्य वर्तते तत्रैव अवधारणम् आधातुं शक्यते अन्यत्र न आधातुं शक्यते अतएव अत्र हेतु भवति तत्रैवोपलब्धेः तत्रैव नाम शास्त्रे शास्त्रे विधेय घटकतया उपलब्धि विषयता तस्य वर्तते लक्ष्य घटकतया उपलब्धि विषयता न अस्ति किन्तु विधेय घटकतया तस्य उपलब्धि विषयता वर्तते विधेय तस्य उपलब्धत्वात् अत्रैव तत्रैव उपलब्धे इत्यर्थः अवयवः तत्रैव उपलभ्यते अवयः कुत्र उपलभ्यते यत्र स भवति अग्रे एतस्य विचारः अपरोऽपि तत्र शोभनः वर्तते तत्र कथयामः वयम् अवयवस्तु अवयवः तत्रैवोपलभ्यते अवयवः तत्रैव अर्थात् स्वकीये अवयविनि एव उपलभ्यते वृक्षस्य शाखा इत्युक्ते सति शाखा तत्र वृक्षे एव उपलभ्यते तर्हि अनवयवः कुत्र उपलभ्यते अनवयस्तु तत्र च अन्यत्र च यः अनवयवः तत्रापि भवति अन्यत्रापि भवति यथा बलाका वृक्षे भी भवति भूमौ अपि भवति कस्मिंश्चित् अन्यत्रापि तिष्ठति जले भवति तो एवम् अनवयवः तत्र भवति अन्यत्र च भवति इति कृत्वा तत्र विषय विचारः भवति अत्रापि तथा दृश्यते शाखा एवमेव तत्र विधेय घटकतया तस्य उपलब्धि विषयता वर्तते तथा शाखायाः वृक्षे उपलब्धता दृश्यते अग्रे एतस्मिन् विषये तत्र समाधानं भविष्यति एकजातीय सम्बन्धेन यस्य उपलब्धता एक जातीय संबंधा कः येन संबंधेन सुकीये अविमिनि तस्य स्थितिः वर्तते तेनैव संबंधेन अन्यत्र उपलब्धता भवेत् अवयविनि अवयवः केन संबंधेन तिष्ठति समवाय संबंधेन तिष्ठति अन्यत्र च संयोगादि संबंधेन वर्तते अतः एक जाति संबंधेन शाखा वृक्षे भूमौ च न भवितुमर्हति यतो हि वृक्षे सा शाखा
समवाय संबंधे न तिष्ठति, भूमौ च संयोग संबंधे न तिष्ठति, यथा बलाका वृक्षे भी संयोग संबंधे न तिष्ठति, भूमौ अपि संयोग संबंधे न तिष्ठति, अतः कुत्रापि समवाय संबंधे न तस्य स्थिते रभावत् सर्वभूत एक जाति संबंधों नाम समवाय संबंधा इति वक्तुं शक्यते। अतः शाखा वृक्षस्य एवे विधेय घटकतया अनुबंधस्य समवायेन सत्त्वात् तत्र अविभक्तं गृह्यते इति तात्पर्यम् एतस्य वर्तते। अतएव अत्र कय्यटः व्याख्याति पूर्वं तत्र ननु वकारस्य वन वृण वृक्षादिषु बहूपलब्धिः न च असौ अनवयवः। भवान् कथयति एक जाति संबंधेन यत्र उपलब्धता भवति सैव संबंध तत्र अत्र वकारः सह वकारः तत्र वन शब्दे तिष्ठति वृण शब्दे तिष्ठति वृक्ष शब्दे तिष्ठति अन्यापि वकार घटितेषु विविधेषु पदेषु तिष्ठति एक जाति संबंधेन सर्वत्र तिष्ठति। तर्हि अत्र अनवयवत्वं वर्तते अवयवत्वं वा इति प्रश्नः। कैयटः समाधानं विदधाति नैष दोषः भिन्न समुदाय विषयं वर्णान्तरमेव तत् अर्थात् प्रत्युच्चारणे शब्दो विद्यते तो तत् समुदाय विषयः वर्णः तत् समुदाय घटकतया तत्र अवयवत्वं वर्तते भिन्न समुदाय घटकतया अनवयत्वं विद्यते अर्थात् वन इति वकारः भिन्नः वृण इति वकारः भिन्नः वृक्ष इत्यकारः वकारः भिन्नः वृक्ष घटकः वकारः वन घटक वनस्य अवयवः न भवितुम् अर्हति वृणस्य अर्थात् वृण शब्दस्य अवयवः न भवितुम् अर्हति किन्तु सः वृक्ष शब्दस्य अवयवः एवमेव सर्वत्र भवति। अतएव उच्यते तत्र भिन्न समुदाय विषय वर्णान्तरमेव तत् यथा तत्र पश्मशान्निकं शकुनि यथा शकुन शकुनिवत् प्रवर्तते वर्ण विषये तत्र वर्णोपलब्धि विषये तत्र चिन्तितं वर्तते अतएव तादृशः विचारः तत्र समर्थः। एवं तत्र वर्णाः वर्णानां स्वरूपं सर्वत्र प्रत्येकं पदे वर्णाः भवन्ति किन्तु तत्र तत्त्वसमुदायघटकतया तेषाम् अवयवत्वं भिन्नसमुदायनिरूपिता अवयवता तत्र नास्ति इति एवं रूपेण स्वीक्रियते। तत्र नागेशभट्टः एतस्य व्याख्यानं विदधाति शकुनि भाष्ये इति यदि पुनरेवे वर्णाः शकुनिव स्युः अन्य भाव्यं तु काल काल शब्द व्यवायात् इत्यत्र एकैव ककारः इति पक्षे न दोषः यदा उच्यते स एव ककारः सर्वत्र विद्यते इति कथं तत्र तथा प्रयोगः भवति तदा उच्यते लोपशास्त्रज्ञानात् पूर्वं यस्तत्रोपलभ्यते एव सः अवयवः अर्थात् लोपशास्त्र प्रवृत्तेः पूर्वं यत्र सः अनुबन्धः उपलभ्यते स तस्यैव अवयवः भवति यदा अत्र उक्तं वर्तते अन्यथा शाखायापि छेदनोत्तरम् अन्यत्रोपलम्भात् तत्रैव उपलम्भाभावेन अनवत्वं स्यात् यथा शाखा वर्तते शाखा वृक्षे तिष्ठति किन्तु शाखाच्छेदनं यदा कश्चन विदधाति भूमौ सा एव शाखा तत्र कथं तत्र अवयवत्वं स्यात् तत्र अवयवत्वं न स्यात् तस्य किन्तु सः वृक्षस्य शाखा यम् अम्बवृक्षस्य शाखा पलासवृक्षस्य शाखा प्लक्षस्य शाखा एव रूपेण कश्चन व्यवहारः दृश्यते लोके एतस्य शाखा एतस्य शाखा इत्युक्ते तत्र अवयवत्वं बोध्यते किन्तु अत्र भूमौ
सा शाखा संयोग संबंधेन तिष्ठति, वृक्षे च समवायेन तिष्ठति, तत्र अव्ययत्वं कथं स्यात्। अतएव तत्र अव्ययत्वं अव्ययत्वं तिष्ठति यतो हि वृक्ष घटकतया अव्ययत्वेन तत्र शाखा तत्र वृक्षे दर्शन तथैव अनुबंधः अपि स्वशास्त्र घटक विधेय घटकतया प्रतीयत एव। घटकतया नाम घटकत्वं नाम तदवयवत्व अर्थात शास्त्र शास्त्रानुपूर्वी घटक या तद अवयवत्वेन बोधितत्व वर्तते। तो शास्त्र बोधि शास्त्र बोधितः यः विधेयः तद तदवयवत्वेन तस्य प्रतीति विषयता वर्तते। एवं तादृशः विचारः अत्र समागतः। अत्र तं विना तत्रोपलभ्यमान मान एव यः, अर्थात वृक्षं विना शाखायाः उपलब्धिः न भवितुम् अर्हति। वृक्षे एव शाखायानां सत्त्वम्। एवमेव अनुबन्धविषयेपि तत्रापि अनुबन्धः शास्त्रघटके विधेये तत्र असमवायेन तिष्ठति, किन्तु प्रयोगघटकतया स न दृश्यते। यथा भूमिघटकतया शाखा समवायेन वृक्षेण तिष्ठति, भूमौ समवायेन तिष्ठति, संयोगेन तिष्ठति, फलतः तत्र अवयत्वं तु वर्तते, किन्तु अयं तस्य अवयवः आसीत् इत्येव व्यवहारः भवति। यदा कस्यचित् व्यक्तिविशेष दुर्घटनायां सत्यां तत्र हस्तच्छेदः भवति चेत् अयम् अस्य हस्तः छिन्नः वर्तते इति व्यवहारः दृश्यते। यद्यपि सः हस्तः तस्य शरीरे सम्प्रतं नास्ति, तथापि तत्र तादृशः व्यवहारः भवति। अवयत्वं तस्य अर्थे छिन्नेऽपि स्यात्, किन्तु तस्य भूतपूर्वत्वं जायते, भूतपूर्वावयत्वं तत्र तिष्ठति, वर्तमानं तु अवयत्वं तत्र तिष्ठति। एवमेव तत्र भवति। अत्र विचारः अग्रे वर्तते। तत्रासरूप सर्वादेशादाप्रतिषेधो पृथक्त्वनिर्देशो नाकारान्तत्वात् इति वार्तिकम्। अर्थात् वासरूपो स्त्रियाम् इति परिभाषासूत्रम् आदाय एकान्तपक्षे दोषः, एवमेव दाधा घ्वदा इति विषये दोषः, एवमेव अनेकाल्शिः सर्वस् इति विषयम् आदाय दोषः। कथम् अत्र ये दोषाः भवन्ति, कथं तेषां प्रकारः इत्तावत् उच्यते। तत्र असरूपविधौ दोषो भवति कर्मण्येण आतोनुसर्गे कः। कर्मण्येण इत्यत्र कर्मण्येण इति शास्त्रघटकतया अणि इति प्रत्ययः यः वर्तते तत्र स्वरूपतया अणि इति स्वरूपं प्रत्ययस्य भवति। आतेनुसर्गे कः आतोनुसर्गे कः इति सूत्रे एतत् शास्त्रविधेयघटकतया यः को इति प्रत्ययः, तत्र ककारानुबन्धः वर्तते। अत्र असरूपता वर्तते, तत्र अणि इति स्वरूपं प्रत्ययस्य, आत्मनुसर्गे कः इति सूत्रे क इति स्वरूपं विधेयस्य वर्तते। तत्र असरूपत्वात् अत्र गोधः कम्बनदः इत्यादिषु पक्षे अण अपि स्यात्, अर्थात् पूर्वं क प्रत्ययः अण प्रत्ययं प्रबाध्य भवति, अनन्तरं वासरूपो स्त्रियाम् इति सूत्रस्य यदि असरूपवाद प्रत्ययः विकल्पेन बाधकः भवति, यदा बाधकः भवति तदा गोधः इति भवति, अण प्रत्ययः भवति,
क प्रत्यय होती, अन्यथा अण प्रत्यय से तत्र दोष। यद्यपि अण प्रत्यय सते सत्य अत्र गोदा इत्येव रूपं स्यात्, तत्र आकार से लोपे कृते सति यथा गोदा तथा कम्बल तथा उभय अण प्रत्यय सत्यपि कार तत्र को प्रत्यय सत्यपि प्रत्यय सत्य। किंतु तत्र दोषः कः भवति? स्वरे दोषः। अतः अत्र एवं दोषः भवति, तत्र कविषयेपि अण प्राप्नोति इति अयम् दोषः। अपरः दोषः भवति सर्वादोषः, यथा दिव औत् इति सूत्रं वर्तते। औत् इति आदेशः, दिव्यम् उद्दिश्य, दिव शब्दम् उद्दिश्य औत् विधीयते। औत् इत्यत्र औकारः एकः, तकारः द्वितीयः, अतः अयम् औत् इति आदेशः अनेकाल भवति। अनेकाल शिश्रवस इति परिभाषय संपूर्णस्य दिव इति शब्दस्य स्थाने औत इति आदेशस्य, तर्हि द्यौ द्यावौ द्यावः इत्यादि द्यौ दिवौ दिवः इति रूपस्य सिद्धिः अत्र न भवतु मरे। द्वितीयः दोषः, तृतीयः दोषः वर्तते दाप प्रतिषेधे प्रत्यक्ष निर्देश कर्तव्य। दादा घदा, तो अत्र दादा घदा दैपौ इति सूत्र स्वरूपं करणीयं भवति, अन्यथा किं स्यात्? अत्र यतो हि धातु द्वयम् दाप लपने दैप शोधने, तो दाप इति धातुः लवणार्थे वर्तते, दैप धातु शोधनार्थे वर्तते। अतः अत्र दापः ग्रहणं तु स्यात्, किन्तु दैपः ग्रहणं न भवेत् दादवद, फलतः दैप शोधने धातो अत्र भू संज्ञा स्यात्। तत्र च अनेके देशा स्युः, अतः अत्र दैप इत्यस्य भूसंज्ञा न भवेत्, तदर्थं दादा गदा दैपौ इति सूत्रस्य स्वरूपं करणीयं भवेत्। अतएव उच्यते दाप प्रतिषेधे पृथक्त्वनिर्देशः कर्तव्यः अदाप दैपौ इति वक्तव्यम्। प्रश्नः भवति किं पुनः कारणं न सिद्ध्यति, अर्थात् तत्र अदापिति निषेधः दैपे कथं दैप दैप धातौ कथं न भवतु मर्। उच्यते अनकारान्तत्वात्, अत्र आकारान्तत्वं नास्ति। प्रश्नः भवति चेत् आदेश उपदेशे शिति सूत्रेण आत्मं क्रियते तद् तथा भवतु अर्हति, ननु चात्वे कृते भविष्यति, तद्धि आत्मं न प्राप्नोति। यदा अत्र आत्मे कृते तत्र निषेधः प्रवर्तेत, तर्हि आत्मेव न स्यात्। कथं? किं कारणम्? अनेजन्तत्वात्। अत्र एजन्तत्वं न भवति आत्मे सति, तर्हि आदेश उद्देश्यति इत्यनेन अत्र यः एजन्ततस्य भवति, अत्र एजन्तत्वं नास्ति। कथमत्र स्यात्? यतो दैप इति वर्तते, पकारः तत्र मध्ये वर्तते, अतः एजन्तत्वाभावात् तत्र आत्मोपि न स्यात्। अयं दोषः तत्र वर्तते। अत्र एतस्मिन् विषयेपि कैयटः व्याख्याति तत्रास्वरूप इति, अनाकारान्तत्वात् इत्येतत् दाप् प्रतिषेधः इत्यनेनैव सामर्थ्यात् सम्बद्धः, अर्थात् अकारान्तत्वात् इत्येतत् दाप् प्रतिषेधः भवति
दैप इत्यस्य रस स्वरूपम से को विषय इति एकांतत्व वैरूप्या समावेश प्रसंग एकांतत्व अत्र वैरूप्य वैरूप्यम भवति अतः स्वरूप प्रत्यय सत्वात् विकल्पेन अत्र बाधकता स्यात् नित्यं बाधकता न स्यात् एते दोषाः अत्र दत्ताः वर्तन्ते एतस्य विषये भाष्यकारः भवति भवतु नाम पक्षद्वयम् एकांतपक्षो भी वर्तते अनेकांतपक्षो भी वर्तते एकांतपक्षे इमे दोषाः त्रयः दोषाः दत्ताः सन्ति भवतु नाम अयं पक्षः त्यज्यते अस्तु तर्हि अनेकांतः अनुबन्धः अनेकांतः इति पक्षः स्वीक्रियते अस्तु तरी इत्यस्य व्याख्यानं प्रदीप कार्या करते कार्य लक्षणाय केवलम अनुबंध उपात्तः न तस्य अवयवायते अर्थात कार्यस्य संपन्नाय कार्य लक्षणाय नाम कार्यस्य संपन्नाय केवलम तदर्थमेव अनुबंध उपात्तः अनुबंध गृहीतः वर्तते न तु तस्य अवयवः यतो हि तस्य अवयवत्वेन लक्ष्य घटकतया प्रयोग घटकतया तस्य प्रतीते रभावः तस्य दर्शनं न भवति श्रवणं न भवति अतः तत्र अव्ययत्वं नास्ति चेत् अवयवः स्यात् प्रयोग घटकतया तस्य स्थितिर्भविन्नाम तन्न दृश्यते अनेकान्ते वृत्तिविशेषः इत्युच्यते अनेकान्तः तत्र पक्षे अनेकान्ते वृत्तिविशेषः अनेकान्ते तत्र वृत्तिविशेषः न स्यात् वृत्तिविशेषाणां किं वृत्तिः वृत्तिपदेन अत्र समासः गृह्यते समासः तथा न स्यात् वृत्तिविशेषो न सिद्ध्यते यथा कीतिणीति इति कार्याणि न सिद्ध्यन्ते ककारः अवयवः इति संज्ञकः यस् णकारः अवयवः इति संज्ञकः यस् एवमेव कित् प्रयुक्तं कार्यं णित् प्रयुक्तं कार्यं ङित् प्रयुक्तं कार्यं ङित् प्रयुक्तं कार्यं प्रवर्तते तो अत्र बहुव्रीहि समासः न भवति अनेकान्तपक्षेषु अवयवः एव नास्ति सः तर्हि एवं रूपेण तत्र कित् इति निर्देशः णिति इतरदेशः तत्प्रयुक्तानि यानि च कार्याणि कथं भवितुमर्हति किं हि स तस्य इत् भवति येन इत् कृतं स्यात् सः अनुबन्धः तस्य किं भवति न किमपि यदा अवयवः एव नास्ति तर्हि कित्त्वं णित्त्वं ङित्त्वं कथं तिष्ठेत एवं तत्र दोषः अत्र भवति एतस्यापि विषये उचित एवं तर्हि अनन्तरः इत्युच्यते यस्य अनन्तरः अनुबन्धः तिष्ठति तत्र कित्त्वं णित्त्वं ङित्त्वं कार्यं भवेन्नाम तत्रापि दोषः भवति अनन्तर इत्युक्ते सत्यम् अनन्तरं नाम तत्समीपे विद्यमानत्वं तत्समीपे विद्यमानता चेत् क्रियते तर्हि समीपत्वं तत्र पूर्वेण सह अपि वर्तते उत्तरेण सह अपि वर्तते फलतः पूर्वोत्तरयोः तत्कार्यप्रसङ्गः स्यात् अनन्तरे चेत् पूर्वोत्तरयोरित् कृतप्रसङ्गः स्यात् यदा भूयिछणकठजिल् इत्यादि सूत्रं वर्तते अत्र भूयिप्रत्ययः छणप्रत्ययः कठच् प्रत्ययः अत्र छणघटकः यः णकारः सः छकारानन्तरोऽपि विहितः णकार तत्र कठ प्रत्यय समीपवर्ती अपि वर्तते तर्हि यथा क्षण प्रत्यय णित् भवति तथैव कठ प्रत्ययो णित् स्यात् यथा क्षण प्रत्यय णित् प्रयुक्तं कार्यं प्रकृतौ भवति तथैव कठ प्रत्यय विधाने सति तत्रापि णित् सम्बन्धि कार्यं प्रकृतौ स्यात् इति अयं दोषः अनंतर चेत पूर्वोत्तर प्रयोग इत्कृत प्रसंग अर्थात इस इत्कृत यत् कार्यम
तथ पूर्व विषय प्रवर्तेत उत्तर विषय प्रवर्तेत अयम दोष भवति। वार्तिककार एतस्य समाधानं विदधाति सिद्धं तु व्यवसित पाठ सिद्धमेत कथम व्यवसित पाठः कर्तव्यः अत्र व्यवसित तत्र गुह्य क्षण स च अवश्यं पाठः कर्तव्यः अत्र व्यवसित पाठ इत्यस्य किं तात्पर्यं व्यवसितानां व्यवच्छिन्नानां विच्छिन्नानां पाठ पृथक पृथक पाठ हुई क्षण कठ जिल एवं रूपेण अत्र तेन अणकारः क्षण समीपवर्ती एव प्रतीतः भवति कट समीपवर्ती प्रतीतः न भवति इति कृत्वा तत्र दोषः न जायते। अत्र अनन्तर इत्युक्ते पूर्व घटकतया तस्य अनन्तरत्वं स्वीक्रियते परघटकतया तस्य अनन्तरत्वं यः पूर्वेण घटितः यः अनुबन्धः तर्हि अनुबन्ध निमित्तकं कार्यं पूर्व प्रत्यय तत्र पूर्वः यः शब्दः तत्रैव भवेत् अन्यत् परस्य न भवेत् इति तत्र चिन्त्यते तथा पूर्वस्यैव असौ अनन्तर न तु परस्य भवति कथं न भवति तत्र तत्रापि तु मध्ये तिष्ठति कालव्यवाय कालस्य तत्र व्यवधानं भवति कियान् कालः तत्र प्रवर्तते उच्यते एकमात्रिकः कालः तत्र यदा भवति चेत् तदा व्यवधानं स्वीक्रियते कालव्यवधानं तत्र कियान् कालः स्यात् तेन व्यवधानं न स्यात् अर्धमात्रिकः कालः कथम् अर्धमात्रिकः कालः स्वीक्रियते एकमात्रिकः कालः व्यवधानत्वेन स्वीक्रियते अर्धमात्रकालिकः व्यवधानं तत्र न स्वीक्रियते तो मानव सामर्थ्यम आश्रित्य एक वर्णोच्चारणानन्तरं द्वितीयस्य वर्णस्य उच्चारणे तत्र अर्धमात्रिकः कालः व्यवहितः भवत्येव नान्तरीयगतया अतः अर्धमात्रकालिकः अर्धमात्रिकं कालस्य यद्व्यवधानं तद्व्यवधानं व्यवधानं नाङ्गीक्रियते तदा मानव सामर्थ्यात् अर्धमात्रिकस्य कालस्य व्यवधानं भवत्येव अतः अत्र कालव्यवधान इति उच्यते अर्धमात्र अधिककालव्यवधानम् अर्धमात्रकालव्यवधानस्य अत्र सत्त्वात् अत्र व्यवधानं स्वीक्रियते अपरोपि तत्र विचारः भवति इतरथा हे कान्तेऽपि सन्देहः अर्थात् अक्रियमाणे व्यवसितपाठे एकान्तेऽपि सन्देहः स्यात् यदा व्यवसितपाठः न स्वीक्रियते तर्हि एकान्तपक्षेऽपि तु सन्देहः भवितुमर्हति यः अनेकान्तवादी हि सः पृच्छति तत्रापि अयं दोषः स्यात् तत्र न ज्ञायते कियं पूर्वस्य भवति औषित् परस्य अवयवः भवति तस्य ज्ञानं कथं स्यात् भाष्यकारः समादधाति तत्र तु सन्देहः न भवितुमर्हति कथं सन्देहमात्रम् एतद् भवति सर्वसन्देहेषु चेत् उपतिष्ठते व्याख्यानतो विशेष विपत्तिर्नहि सन्देहाद् लक्षणम् यत्र क्वचित् सन्देहः वर्तते तत्र व्याख्यानेन निर्णयः क्रियते तत्सन्देहस्य निवृत्तिः क्रियते तत्र व्याख्यायते अनुबन्धः पूर्वघटकस्यैव तत्र कार्यं करोति परघटकस्य कार्यं न करोति अत्र भूय क्षणकटजिल् इत्यत्र अनुबन्धः णकारः णकारः क्षणकटकः णकारः तस्मात् पूर्वः कः क्षौ वर्तते तस्यैव अत्वेन बोधितः भवति कठ इत्यस्य अव्यत्वेन बोधितः न भवति इति एवं रूपेण व्याख्यायते। द्वितीयं समाधानं वर्तते अत्र वृत्ताद्वा अत्र वृत्तं नाम प्रयोगः
वृत्ताद्वा अर्थात प्रयोगात्वा वृत्ताद्वा सिद्धमेतत् वृद्धि वृद्धिम अंतम आद्युदात्तम दृष्ट्वा इदिति व्यवस्येयम् वृद्धि वृद्धि कार्यम अणित प्रत्ययपि भवति इत प्रत्ययपि भवति अतः तत्र स्वरे दोषा भवति स्वरे भेदा भवति अणित प्रत्यय कृते सति अंतोदात्तता भवति इत प्रत्यय कृते सति आद्युदात्तता भवति इति अयम भेद अतएव वृत्ताद्वा सिद्धमेत वृद्धिम वृद्धिमन्तम् आद्युदात्तम् दृष्ट्वा यत्र वृद्धि भवति तत्र आद्युदात्तम् अपि दृश्यते इति यत् भवति तत्र भिन्नम् तत्र इति भवति अर्थात् तत्र इत प्रत्ययः भवति वृद्धिर् भवति वृद्धि आद्युदात्तम् भवति चेत् तत्र इत इति व्यवसेयम् अंतोदात्तम् दृष्ट्वा किदिति यत्र अंतोदात्तम् भवति तत्र कित् च इति अंतोदात्तम् जायते अतः अत्र एवं रूपेण प्रयोगात् तस्य सिद्धिर्भवति कैयटः एतस्य व्याख्यानं विद्धाति वृत्तं प्रयोगः ननु आचार्यो भवतु वृत्तज्ञः शिष्यास्तु कथं प्रतिपद्यन्ते अर्थात् वृत्तेः ज्ञानं वृत्तस्य ज्ञानं तत्र आचार्यः कर्तुम् अर्हति सः जानाति पूर्वमेव शिष्य कथम तस्य ज्ञानं कुर्यात् उच्यते व्याख्यानात् चेत् पूर्वमेव एतदुक्तं वृत्ताद्वा इत्यनेन किं तदुच्यते नैष दोषः पूर्वं हेतुरहितं व्याख्यानम् उक्तं हेतुरहितं तथा व्याख्यानमुक्तं वृत्ताद्वा इत्यनेन हेतुः उच्यते तो तस्मिन् प्रतिपन्ने साध्यं स्वयमेव अवैत् पूर्वं व्याख्यानं किमस्ति इतरथा हि एकान्तेऽपि सन्देहः तत्र उक्तम संदेह मात्रम एतद् भवति सर्व संदेहेषु चेत् उपलक्ष्य उपतिष्ठते व्याख्यानतो विशेष प्रकरणे संदेह अर्थात अनया परिभाषा एव तत्र व्याख्यान निर्णयः यथा आचार्यः कुर्वन् तथा शिष्यापि कर्तुम् अर्हन्ति तत्र आचार्य सरणीम् आश्रित्य इति तस्य तात्पर्यम् एवं भाष्यकारेण तस्य व्याख्यानं विहितम् अग्रे पुनः अपि तत्र विचारः भवति युक्तं पुनर्यद् वृत्तनिमित्तको नाम अनुबन्धः स्यात् न अनुबन्धनिमित्ते नाम वृत्तेन भवितव्यम् अर्थात् अत्र अनुबन्धः वृत्तनिमित्तकः वृत्तनिमित्तकानां प्रयोगनिमित्तकः भवति अनुबन्धनिमित्तकेन नाम वृत्तेन न भवितव्यम् अनुबन्धनिमित्तकत्वेन वृत्तस्य ग्रहणं न भवति इत्यर्थः यदि भवतः कथनस्य आशयः तिष्ठति एतत् समाधानं भवति वृत्तनिमित्तकः एव अनुबन्धः अनुबन्धस्य उपयोगिता एव भवति प्रयोगसिद्धये प्रयोगसिद्धिर्भवतु तदर्थमेव अत्र अनुबन्धः भवति अतः भाष्यकारः तत्र समाददाति वृत्तनिमित्तकः एव अनुबन्धः वृत्तज्ञो हि आचार्यः अनुबन्धान् आसजति असजित नाम अनुबंधान तत्र संबध्नाति तस्मिन् विधेय तत्र प्रत्यज्ञ आचार्य अनुबंधान असजति कुत्र असजति कुत्र संबध्नाति विधेय संबध्नाति शास्त्र घटक घटकम यह विधेय तत्र संबन्धादित्यर्थः पुनः क्षेपः भवति उभयम् इदम् अनुबन्धोक्तेषु उक्तम् अनेकान्तः अनेकान्तः इति किमत्र न्यायः अत्र विचारः सञ्जातः कः विचारः सञ्जातः यत्र अयं पक्षः वर्तते एकान्तः अनुबन्धः इत्यस्य अपरः पक्षः वर्तते अनेकान्ताः अनुबन्धाः इति उभयोः पक्षयोः कः पक्षः ज्यायान् इति प्रश्नः एतस्मिन् विषये भाष्यकारः वदति एकान्ता इत्येव न्याय्यम् अनुबन्धः एकान्तः इत्येव पक्षः न्यायसङ्गतः वर्तते तर्कसङ्गतः वर्तते कुत एतत् अत्र हेतुर्व्यपदिष्टः
यच्च नाम सहेतुकम तन्यायम, अर्थात यह हेतु अत्र तत्र व्युपदिष्टः दर्शितः। कहा हेतु दृष्टिता शास्त्र घटकतया, शास्त्र ये शास्त्र घटकतया विधेय तस्य तदवयत्वेन दर्शनात्, अर्थात विधेय घटकतया तस्य अवयत्वम तत्र वर्तते अनुबंधे, इति हेतु तत्र वर्तते। तो यच्च नाम सहेतुकम तन्यायम यत्र सद्धेतुर्भवति, सहेतुकम हेतु अस्ति यस्य, तो हेतुना सह वर्धते इति सहेतुकः, एवं वक्तुं अपि शक्यते। सहेतुकम तत् यन्नाम सहेतुकम, हेतुना सह वर्धते तत् सहेतुकम, तेन सहेति तुल्योगे इत्यनेन अत्र समासः शेषाद् विभाषा इत्यनेन कः प्रत्ययः, तत्सहेतुकं तन्न्याय्यम्। अत्र एतस्य व्याख्यानं नागेशः कथयति, अनवयवत्वेन शोकानां णादेरित्वानापत्तिः प्रत्यादित्वाभावात् चेद् अवयत्वं न स्वीक्रियते, तर्हि तत्र यत्र णो इति वर्तते यथा णमुल् इत्यत्र ण वर्तते, एवं श वर्तते श प्रत्यय इत्यत्र शकारः, को वर्तते यथा कानच् इत्यादि प्रत्यय, एतेषां ण शक इत्यनां तत्र प्रत्ययादौ प्रत्ययस्य आदित्येन अव्यक्षणात् अनेकान्तत्वपक्षे तेषां इत्संज्ञेयुनि स्यात्, यतो हि चुटु इति सूत्रं लशक्व तद्धिते इति सूत्रं तत्र प्रत्ययादिनावेव तत्र चवर्गटवर्गाणां खगवर्गाणां एतेषां तत्र इत्यादीनां तत्र इत्संज्ञां एतानि सूत्राणि विदधति। अत्र न भवितुमर्हति तथा, एवमेव अन्त्यत्वाभावात् इषादेः सस्य इत्वानापत्तिः, यदा इदम् इषित्यत्र इषित्यत्र सर्वादेशत्वं न शकारस्य संज्ञाभावात् इति अयं दोषः। अन्त्यादिशब्दयोः पूर्व पर पूर्व समीबोधकत्वेन लक्षणैव दोषः, चेत् अन्त्यादिशब्दाः ये सन्ति तत्र लक्षणा क्रियते, अन्ते इति शब्दः अन्त्यसमीपबोधकः, आदि शब्दः आदि समीपबोधकः, अर्थात् चुटु इत्यादौ तत्र आदि शब्दः आदि समीपबोधकः, तो प्रत्यय प्रत्ययादि घटकः चवर्गः टवर्गः यः तस्य इत्संज्ञा भवति, प्रत्ययादि घटकः यः तत्र लकारः शकारः कवर्गः तस्य इत्संज्ञा भवति, एवं रूपेण तत्र कल्पनीयसः। हलन्तम् इत्यत्र तत्र अन्त्यघटकः यः हल् तस्य इत्संज्ञा भवति, एवं रूपेण लक्षणा कृता स्यात् अनेकान्तत्वपक्ष। एवं दधनश्चकारस्य वैयर्थ्यापत्तिस्य, मात्र दधनच् तो मात्रच् इति चकारस्य समीपवर्तित्वात् दधनच् इत्यत्रापि चित् कार्यं स्वयमेव स्यात्, दधनच् इत्यत्र चकार अनुबन्धस्य आवश्यकता एव नासीत्, फलतः दधनश्चकारस्य वैयर्थ्यापत्तिस्य, यतो हि गुणिषण कठ इत्यादि विहिते णित्व प्रयुक्त कार्यम तत्र कठ प्रत्ययेपि भवेत्, तत्र वृद्ध्यापत्ति स्यात्। एवं च एते दोषाः भवन्ति अनेकान्तत्वपक्ष, तत्रापि आक्षेपः भवति, भवान् कथयति एकान्तः इत्येव न्यायम्, किन्तु एकान्तपक्षे बहवः दोषाः तत्र पूर्वं दत्ताः, ननु चोक्तं तत्र स्वरूप सर्वादेशादाप् प्रतिषेधे पृथक्त्व निर्देशो नाकारं तत्त्वात्, एवं रूपेण तत्र अस्वरूप विषये अण क प्रत्ययोः विषये तत्र वैकल्पेन बाधकत्वं स्यात्, एवं सर्वादेश दिव औचित सर्वादेश प्रसंगः स्यात्, एवमेव
तत्र दाधा गोदापित्यत्र दैपीत्यस्य निषेधनाय भूसंज्ञा भवति कृत्वा दाधा गोदाप दैपौ इति सूत्रस्य स्वरूपस्य इष्टति भवेत् एवं भूताः तत्र दोषाः दत्ताः सन्ति। तत्र किं करणीयम्? एतत् समाधानं किं स्यात्? भवान् तु कथयति एकान्ताः इत्येव नैव। तर्हि पूर्वे दत्तानां दोषानां समाधानं कथं स्यात्? भाष्यकारः कथयति तत्रापि समाधानं वर्तते। असरूप विधौ तावन्न दोषः, तत्र क्रमशः दोषनिरसनं क्रियते भगवता भाष्यकारेण। प्रथमः दोषः कः? असरूप विधौ, तत्र अणविषये को प्रत्यय विषये तत्र उभयोः उत्सर्गापवाद सम्बन्धः, तत्र वासरूपो स्त्रियाम् इति नियमेन अत्र वैकल्पेन बाधकत्वं स्यात्, तेन एकदा अण प्रत्यय स्यात्, एकदा क प्रत्यय स्यात्, गोदा कम्बलदा इत्यादिषु अत्र गृहां ददाति गोदा, कम्बलं ददाति कम्बलदा इत्यादि स्थलेषु। भाष्यकारः तत्र ज्ञापयति, आचार्यप्रवृत्तिर्ज्ञापयति, नानुबन्धकृतम् असारूप्यं भवति। कथम्? अत्र दधाति दधात्योर्विभाषां शास्ति, अत्र दधाति दधात्योर् यत्र विभाषा कथनं वर्तते, वैकल्पिक कथनं वर्तते, तेन ज्ञायते यत् अनुबन्धकृत असारूप्यं न गृह्यते, अन्यथा अत्र विभाषा कथनं व्यर्थं स्यात्। एवमेव यदुक्तं सर्वादेशः दिवौदित्यत्र तत्रापि आचार्यप्रवृत्तिर्ज्ञापयति न अनुबन्धकृतम् अनेकाल्त्वं भवति यदयं शित सर्वस्य इति कथयति, अत्रापि तथैव दोषः सर्वादेशविषये कथयति। कथं दोषः तत्र भवति चेत् अनुबन्धकृतम् अनेकाल्त्वं विवक्षितं स्यात्, तर्हि अनेकाल शित सर्वस्य इति सूत्रे शित ग्रहणं व्यर्थं स्यात्, यतो यत्रापि शित वर्तते सः स्वयमेव अनेकाल तिष्ठति, शकारस्य तत्र सत्त्वात् फलतः अनेकाल्त्वादेव सर्वादेशत्वं स्यात्, पुनः अनेकाल शिश्रवते शित ग्रहणं किमर्थम्? तच्च व्यर्थी भूय कल्पयति नानुबन्ध कृतमनेकाल्त्वम्, अनुबन्ध कृत अनेकाल्त्वं न भवति, फलतः अत्र दोषः न जायते। एवमेव तत्र दाप दैप विषये यद् भवान् उचित कथितवान्, तत्र आत्मं स्यात् तर्हि दापस्वरूपं स्यात्, तर्हि आत्मं न भवितुम् अर्हति, यतोहि दैप इति अनेजन्तत्वं वर्तते, मध्ये ककारः वर्तते, अनुबन्धस्य तत्र दो तत्र सत्त्वात् कथमत्र आत्मं भवतु भवेत् इति प्रश्नः। तत्र समाधानं चेत् दाप प्रतिषेधे पृथक् निर्देशः कर्तव्यः, दाप निर्देशे प्रतिषेधे तत् पृथक् निर्देशः दैप इत्यस्यापि कथनं करणीयं, दाधा गोदा दैपौ इति सूत्रस्य स्वरूपं भवेत्, उच्यते न कर्तव्यः। कथम्? आचारप्रवृत्तिर्ज्ञापयति नानुबन्धकृतम् अनेजन्तत्वम्, अनुबन्धम् आदाय तथा अनेजन्तत्वं न स्वीक्रियते। अत्र प्रमाणं किं वर्तते? ऊदीचा माङ्गो व्यतिहारे, अत्र मेङ् इति धातु, मेङ् इति धातोः स्वरूपम् अत्र ऊदीचा माङ्गो व्यतिहारे इत्यत्र माङ्गा इति स्वरूपं दत्तं वर्तते, धातुत्र मेङ् वर्तते चेत् अनुबन्धकृतं तत्र अनेजन्तत्वं भवेत्, तर्हि माङ्गः इति निर्देशः भाष्यकारस्य सूत्रकारस्य कथं स्यात्? असङ्गतं स्यात्। माङ्गः इति निर्देशः एव व्यर्थीभूय कल्पयति यत् न अनुबन्धकृतम् अनेजन्तत्वम्, अनुबन्धकृतम् अनेजन्तत्वं वर्तते। तु मेङ् इति स्वरूपेऽपि तत्र ङकारस्य व्यवधानस्य तत्र सत्त्वादपि तत्र एजन्तत्वं स्वीक्रियते, अत्र आत्वे सति माङ् इति रूपं तथा निष्पद्यते, तेन उदीचा माङ्गो व्यतिहारे इति निर्देशः तत्र सिद्ध्यति। एवं रीत्या
अत्र एतादृशः व्याख्यानं संजातं सानुबन्धकस्य आत्मभूतस्य ग्रहणं करोति इत्थं तस्य लोपाहितसूत्रस्य व्याख्यानं संपूर्णं भवति भूयान् विचारः शोवनश्च विचारः प्रदर्शितः एतस्मिन् सूत्रे अत्र तिस्रः परिभाषाः अपि व्याख्याताः वर्तन्ते यदि एतत् सूत्रस्य वैशिष्ट्यम् अस्ति अस्तु तर्हि सर्वेभ्यो नमः जयत संस्कृतम् जयतु भारतम्।